श्रीहरये नमः। दशमस्कन्धः। अथ तृतीयोऽध्यायः। श्रीशुक उवाच। अतः सर्वगुणोपेतः कालः परमशोभनः यर्ह्येव जनजन्मर्क्षं शान्तर्क्षग्रहतारकं दिशः प्रसेदुर्गगनं निर्मलोड्गणोदयं महीमङ्गलभूयिष्ठ पुरग्रामव्रजाकर नद्यः प्रसन्नसलिला ह्रदा जलरुहश्रियः द्विजालीकुलसन्नादस्तबकावनराजयः ववौ वायुः सुखस्पर्शः पुण्यगन्धवः शुचिः अग्नयश्च द्विजातीनां शान्तास्तत्र समिन्दत मनांस्यासन् प्रसन्नानि साधूनामसुरदृहां जायमाने जने तस्मिन् नेदुर्दुन्दुभयो दिवि जहुः किन्नरगन्धर्वाः तुष्टुवः सिद्धचारणाः विद्याधर्यश्च ननृतुः अप्सरोभिः समं तदा मुमुचुर्मुनयो देवाः सुमनांसि मुदान्विताः मन्दं मन्दं जलधरा जगर्जुरनुसागरं निशीते तम उद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीद् यथा प्राच्यां दिशेन्दुरिव पुष्कलः तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदार्युधायुधं श्रीवत्सलक्ष्मं गलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोधसौभगं मकार्हवैदूर्यकिरीटकुण्डल त्विषा परिष्वक्तसहस्रकुन्तलम् उद्दामकाञ्च्यङ्गदकङ्कणादिभिः विरोचमानं वसुदेव ऐक्षत तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदार्युधायुधं श्रीवत्सलक्ष्मं गलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोधसौभगं महार्घवैदूर्यकिरीटकुण्डलत्विषा परिष्वक्तसहस्रकुन्तलम् उद्दामकाञ्च्यङ्गदकङ्कणादिभिः विरोचमानं वसुदेव ऐक्षत। वृन्दावनकुञ्जविहारी लाल की जय। नारायण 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 सविस्मयोत्पुल्लविलोचनो हरिं सुतं विलोक्यानकदुन्दुभिस्तदा कृष्णावतारोत्सवसम्भ्रमोऽस्पृशन् मुदा द्विजेभ्यो युतमाप्लुतो गवाम् अतैनमस्तौ दवदार्यपूरुषं परं नताङ्गकृतदिः कृताञ्जलिः स्वरोचिषा भारतसूतिका गृहं विरोचयन्तं गदभि प्रभाववित् वसुदेव उवाच विदितोऽसि भवान् साक्षात् पुरुषः प्रकृते परः केवलानुभवानन्दस्वरूपः सर्वबुद्धिदृक् स एव स्वप्रकृत्येदं सृष्ट्वाग्रे त्रिगुणात्मकं तदनुत्वं ह्यप्रविष्टः प्रविष्ट इव भाव्यसे यते मे विकृता भावाः तथा ते विकृतैः सह नानावीर्याः पृथग्भूता विराजं जनयन्ति हि सन्निपत्य समुत्पाद्य दृश्यन्तेऽनुगता इव प्रागेव विद्यमानत्वात् न तेषामिह सम्भवः एवं भवान् बुद्ध्यनुमेयलक्षणैः ग्राह्यैर्गुणैः सन्नपि तद्गुणाग्रहः अनावृतद्वाद् बहिरन्तरं न ते सर्वस्य सर्वात्मन आत्मवस्तुनः ययात्मनो दृश्यगुणेषु सन्निति व्यवस्यते स्वव्यतिरेकतो बुधः विनानुवादं न च तन्मनीषितं सम्यक् यतस्त्यक्तमुपाददत्पुमान् त्वत्तोऽस्य जन्मस्थितिसंयमान् विभो वदन्त्यनीहादगुणादविक्रियात्
त्वयीश्वरे ब्रह्मणि नो विरुध्यते त्वदाश्रयद्वादुपचर्यते गुणैः सत्त्वं त्रिलोकस्थितये स्वमायया बिभर्षि शुक्लं खलु वर्णमात्मनः सर्गाय रक्तं रजसोपबृंहितं कृष्णं च वर्णं तमसा जनात्यये त्वमस्य लोकस्य विभोरिरक्षुः गृहेऽवतीर्णोऽसि ममाखिलेश्वर राजन्यसंज्ञासुरकोटियूतपैः निर्व्यूह्यमानानि गनिष्यसे च मुहुः अयं त्वसभ्यस्तव जन्मनौ गृहे शुद्ध्वाग्रजांस्तेऽन्यवदीत् सुरेश्वर सतेऽवतारं पुरुषैः समर्पितं श्रुत्वा तु नैवाभिसरत्युधायुधः श्रीशुक उवाच अतैनमात्मजं वीक्ष्य महापुरुषलक्षणं देवकी तमुपाधावत् कंसाद्भीता शुचिस्मिता देवक्युवाच रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षात् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः सोऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामागुश्चेष्टते येन विश्वं निमेषादेर्वत्सरान्तो महीयान् तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्यो व्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाद्य गच्छत् त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्थश्चेते मृत्युरस्मादपैति सत्त्वं घोरादुग्रसेनात्मजान्नः त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं छेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां कृषिष्टाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवद्धेतोः कंसादकमदीरधीः उपसंहर विश्वात्मन् अधो रूपम् अलौकिकं शङ्खचक्रगदा पद्मश्रियाजुष्टं चतुर्भुजं विश्वं यदेतत् स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगोऽभूत् अहो नृलोकस्य विडम्बनं हि तत् श्रीभगवानुवाच त्वमेव पूर्वसर्गे भूः पृष्णिस्वायम्भुवे सति तदायं सुतपा नाम प्रजापतिरकल्मषः युवां वै ब्रह्मणादिष्टौ प्रजासर्गे यदा ततः सन्नियम्येन्द्रियग्रामं ते पाते परमं तपः वर्षवाता तपहिम घर्मकालगुणाननो सहमानौ श्वासरोध विनिर्धूतमनोमलौ शीर्णपर्णानिलाहारौ उपशान्तेन चेतसा मत्तः कामानभीप्सन्तौ मदाराधनमीहतुः एवं वां तप्यतोस्तीव्रं तपः परमदुष्करं दिव्यवर्षसहस्राणि द्वादशेयुर्मदात्मनोः तदा वां परितुष्टोऽहम् अमुना वपुषा नगे तपसा श्रद्धया नित्यं भक्त्या च हृदि भावितः प्रादुरासं वरदरोड युवयो कामदित्सया व्रियतां वर इत्युक्ते मादृशो वां वृतः सुतः अजुष्टग्राम्यविषयौ अनपत्यौ च दम्पती न वव्रातेपवर्गं मे मोहितौ मम मायया गते मयि युवां लब्ध्वा वरं मत्सदृशं सुतं ग्राम्यान् भोगान् अभुञ्जातां युवां प्राप्तमनोरथो अदृष्टवान्यतमं लोके शीलौदार्यगुणैः समम् अहं सुतो वामभवं पृश्निगर्भ इति श्रुतः तयोर्वां पुनरेवाहम् अदित्यामास कश्यपात् उपेन्द्र इति विख्यातो वामनत्वाच्च वामनः तृतीयेऽस्मिन् भवेऽहं वै तेनैव वपुषा तव जातो भूयस्तयोरेव सत्यं मे व्याहृतं सति एतद्वां दर्शितं रूपं
प्राग्जन्मस्मरणाय मे नान्यता मद्भवं ज्ञानं मर्त्यलिङ्गेन जायते। युवां मां पुत्रभावेन ब्रह्मभावेन चासकृत् चिन्तयन्तौ कृतस्नेहौ यास्येते मद्गतिं परां। श्रीशुक उवाच इत्युक्त्वासीत् हरिस्तूष्णीं भगवान् आत्ममायया पित्रोः सम्पश्यतो सद्यो बभूव प्राकृतः शिशुः। ततश्च शौरिर्भगवत्प्रचोदितः सुतं समादाय ससूतिका गृहात्। यदा बहिर्गन्तुमियेष दर्ह्यजा या योगमाया जनिनन्दजायया तया हृतप्रत्यय सर्ववृत्तिषु द्वास्तेषु पौरेष्वपि शायितेष्वत। द्वारस्तु सर्वाः पिहिता दुरत्यया बृहत्कपाटाय सकीलशृङ्खलैः। ता कृष्णवाहे वसुदेव आगते स्वयं व्यवर्यन्त यथा तमोरवेः। ववर्षपर्जन्य उपांशुगर्जितः शेषोन्वगाद्वारि निवारयन् पणैः। मघो निवर्षत्यसकृत्य मानुजा गम्भीरतो यौगजवोर्मिपे निला। भयानकावर्तशताकुला नदी मार्गं ददौ सिन्धुरिव श्रियः पतेः। नन्दव्रजं शौरिरुपेत्य तत्र तान् गोपान् प्रसुप्तान् उपलभ्य निद्रया। सुतं यशोदाशयने निधाय तत्सुतामुपादाय पुनर्गृहानगात्। देवक्याः शयनेऽन्यस्य वसुदेवो तदारिकां प्रतिमुच्य पदोर्लोकम् आस्ते पूर्ववदावृतः। यशोदानन्दपत्नी च जातं परमबुध्यत न तल्लिङ्गं परिश्रान्ता निद्रया अपगतस्मृतिः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कृष्णजन्मनि तृतीयोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः।